श्री मांगल्यस्तवः दाल्भ्यः कार्यारंभेषु सर्वेषु दुःस्वप्नेषु च सत्तम अमंगल्येषु दृष्टेषु यज्जप्तव्यं तदुच्यताम् येनारंभाश्च सिद्ध्यन्ति दुःस्वप्नश्चोपशान्तये अमंगलानां दृष्टानां परिहारश्च जायते। श्रीपुलस्त्यः जनार्दनं भूतपतिं जगद्गुरुं स्मरन् मनुष्यः सततं महामुने दुष्टान्यशेषाण्यपहन्ति साधयति अशेषकार्याणि च यान्यभीप्सति। शृणुष्व चान्यद्गदतो ममाखिलं वदामि यत्ते द्विजवर्यमङ्गलम् सर्वार्थसिद्धिं प्रददाति यत्सदा निहन्त्यशेषाणि च पातकानि। प्रतिष्ठितं यत्र जगच्चराचरं जगत्त्रये यो जगतश्च हेतुः जगच्च पात्यत्ति च यस्स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः। व्योमाम्बुवायवग्निमहीस्वरूपैः विस्तारवाण्योऽणुतरोऽणुभावात् अस्थूलसूक्ष्मः सततं परेश्वरो ममास्तु माङ्गल्यविवृद्धये हरिः। यस्मात् परस्मात् पुरुषादनन्तात् अनादिमध्यादधिकं न किञ्चित् स हेतुहेतुः परमेश्वरेश्वरो ममास्तु माङ्गल्यविवृद्धये हरिः। हिरण्यगर्भाच्युतरुद्ररूपी सृजत्यशेषं परिपाति हन्ति गुणाग्रणीर्यो भगवान् स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः। परसुराणां परमोसुराणां परोयतीनां परमो मुनीनां परस्समस्तस्य च यस्स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः। ध्यातो मुनीनामपकल्मषैर्यो ददाति मुक्तिं परमेश्वरेश्वरः मनोभिरामः पुरुषः स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः। सुरेन्द्रवैवस्वतवित्तपाम्बुप स्वरूपरूपी परिपाति यो जगत् स शुद्धशुद्धः परमेश्वरेश्वरो ममास्तु माङ्गल्यविवृद्धये हरिः। यन्नामः सङ्कीर्तनतो विमुच्यते हि अनेकजन्मार्जितपापसञ्चयात् पापेन्धनाग्निः स सदैव निर्मलो ममास्तु माङ्गल्यविवृद्धये हरिः। येनोद्धृतेयं धरणीरसातलात् अशेषसृष्टिस्थितिकारणादिकम् बिभर्ति विश्वं जगतः स मूलं ममास्तु माङ्गल्यविवृद्धये हरिः। पादेषु वेदा जठरे चराचरं रोमस्वशेषा मुनयो मुखे मखाः यस्येश्वरेशस्य स सर्वदा प्रभुः ममास्तु माङ्गल्यविवृद्धये हरिः। समस्तयज्ञाङ्गमयं वपुः प्रभोः यस्याङ्गमीशेश्वर संस्तुतस्य वराहरूपी भगवान् स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः। विक्षोभ्य सर्वोदधितो यसंभवं दधारधात्रीं जगतश्च यो भुवम् यज्ञेश्वरो यज्ञपुमान् स सर्वदा ममास्तु माङ्गल्यविवृद्धये हरिः।
पातालमूलेश्वर भोगि संहतो विन्यस्य पादौ पृथ्वीं च बिभ्रतः यस्योपमानं नवभूवसोच्युतो ममास्तु मांगल्य विवृद्धये हरिः सघर्घरं यस्य च बृंहितं मुहुः सनन्दनाद्यैर्जनलोकसंश्रितैः श्रुतं जयेत् युक्तिपरैः स सर्वदा ममास्तु मांगल्य विवृद्धये हरिः एकार्णवाद्यस्य महीयसो महीम आदाय वेगेन खमुत्पतिष्यतः नतं वपुर्योगिवरैः स सर्वदा ममास्तु मांगल्य विवृद्धये हरिः हतो हिरण्याक्ष महासुरः पुरा पुराण पुंसा परमेण येन वराह रूपस्स पतिः प्रजापतिः ममास्तु मांगल्य विवृद्धये हरिः दंष्ट्राकरालं सुरभीतिनाशकं कृतं वपुर्दिव्यनृसिंहरूपिणा त्रातुं जगद्येन स सर्वदा प्रभुः ममास्तु मांगल्य विवृद्धये हरिः दैत्येन्द्रवक्षस्थलदारदारुणैः करेरुहैर्यः क्रकचानुकारिभिः छिच्छेदलोकस्य भयानि सोच्युतो ममास्तु मांगल्य विवृद्धये हरिः दन्तान्तदीप्तद्युतिनिर्मलानि यः चकार सर्वाणि दिशां मुखानि निनाद वित्रासि तदानवो ह्यसौ ममास्तु मांगल्य विवृद्धये हरिः यन्नामः संकीर्तनतो महाभयात् विमोक्षमाप्नोति न संशयं नरः स सर्वलोकार्तिहरो नृकेसरी ममास्तु मांगल्य विवृद्धये हरिः सटाकराळभ्रमणानिलाहताः स्फुटन्ति यस्याम्बुधराः समन्ततः स दिव्यसिंहो स्फुरितानलेक्षणो ममास्तु मांगल्य विवृद्धये हरिः यदीक्षणज्योतिषिरश्मिमण्डलम् प्रलीनमीशन्नरराजभास्वतः कुतश्चशाङ्कस्य स दिव्यरूपधृक् ममास्तु मांगल्य विवृद्धये हरिः अशेष देवेश नरेश्वरेश्वरैः सदास्तु तं यच्चरितं महाद्भुतं स सर्वलोकार्तिहरो महाहरिः ममास्तु मांगल्य विवृद्धये हरिः द्रवन्ति दैत्याः प्रणमन्ति देवताः नश्यन्ति रक्षांस्यपयान्ति चारयः यत्कीर्तनात् सोद्भुतरूपकेसरी ममास्तु मांगल्य विवृद्धये हरिः ऋक्पावितं यो यजुषा हि श्रीमत् सामध्वनिध्वस्तसमस्तपातकम् चक्रे जगद्वामनकः स सर्वदा ममास्तु मांगल्य विवृद्धये हरिः यत्पादविन्यासपवित्रतां मही ययौ वियच्यर्गजुषामुदीरणात् स वामनो वामशरीररूपधृक् ममास्तु मांगल्य विवृद्धये हरिः यस्मिन् प्रयाते सुरभूभृतो ध्वरात् न नाम खेदादवनिः स सागरा स वामनः सर्वजगन्मयः सदा ममास्तु मांगल्य विवृद्धये हरिः महाद्भुते दैत्यपतेर्महाध्वरे यस्मिन् प्रविष्टे क्षुभितं महासुरैः
स वामनोऽन्तस्थित सप्तलोकधृक् ममास्तु माङ्गल्य विवृद्धये हरिः सङ्घैः सुराणाम् दिवि भूतलस्थितैः तथा मनुष्यैर्गगने च खेचरैः स्तुतः क्रमाद्यः प्रचचार सर्वदा ममास्तु माङ्गल्य विवृद्धये हरिः क्रान्त्वा धरित्रीम् गगनम् तथा दिवम् मरुत्पतेर्यः प्रददौ त्रिविष्टपम् स देवदेवो भुवनेश्वरेश्वरो ममास्तु माङ्गल्य विवृद्धये हरिः अनुग्रहम् चापि बलेरनुत्तमम् चकार यश्चेन्द्रपदोपमम् क्षणात् सुरांश्च यज्ञांश भुजः स सर्वदा ममास्तु माङ्गल्य विवृद्धये हरिः रसातलाद्येन पुरा समाहृताः समस्तवेदा जलचाररूपिणा स कैटभारिर्मधुहाम्बुशायी ममास्तु माङ्गल्य विवृद्धये हरिः निःक्षत्रियाम् यश्च चकारमेदिनीम् अनेकशो बाहुवनम् तथाच्छिनत् यः कार्तवीर्यस्य सभार्गवोत्तमो ममास्तु माङ्गल्य विवृद्धये हरिः निहत्य यो वालिनमुग्रविक्रमम् निबध्य सेतुम् जलधौ दशाननम् जघान चान्यान् रजनीचरानसौ ममास्तु माङ्गल्य विवृद्धये हरिः चिक्षेप बालः शकटम् बभञ्जयो यमार्जुनम् कंसमरिम् जघान च ममर्द चाणूरमुखान् स सर्वदा ममास्तु माङ्गल्य विवृद्धये हरिः प्रातः सहस्रांशु मरीचि निर्मलम् करेण बिभ्रद् भगवान् सुदर्शनम् कौमोदकीम् चापि गदामनन्तो ममास्तु माङ्गल्य विवृद्धये हरिः हिमेन्दुकुन्दस्फटिकाभनिर्मलम् मुखानिलापूरितमीश्वरेश्वरः मध्याह्नकालेऽपि सशङ्खमुद्वहन् ममास्तु माङ्गल्य विवृद्धये हरिः तथा पराह्णे प्रविकासि पङ्कजम् वक्षस्थलेन श्रियमुद्वहन् हरिः विस्तारि पद्मायतपत्रलोचनो ममास्तु माङ्गल्य विवृद्धये हरिः सर्वेषु कालेषु समस्तदेशेषु अशेषकार्येषु तथेश्वरेश्वरः सर्वैः स्वरूपैर्भगवाननादिमान् ममास्तु माङ्गल्य विवृद्धये हरिः एतत्पठन्दाल्भ्यः समस्तपापैः विमुच्यते विष्णुपरो मनुष्यः सिद्ध्यन्ति कार्याणि तथास्य सर्वान् अर्थानवाप्नोति यथेच्छते तान् दुःस्वप्नः प्रशममुपैति पठ्यमाने स्तोत्रेऽस्मिन् श्रवणविधौ सदोद्यतस्य प्रारम्भो द्रुतमुपयाति सिद्धिमीशः पापानि क्षपयति चास्य देवदेवः माङ्गल्यम् परमपदम् सदार्थसिद्धिम् निर्विघ्नामधिकफलाम् श्रियम् ददाति किम् लोके तदिह परत्र चापि पुंसाम् यद्विष्णुप्रवणधियाम् न दाल्भ्यसाध्यम् देवेन्द्रस्त्रिभुवनमर्थमेकपिङ्गः संसिद्धिम् त्रिभुवनगाम् चकार्तवीर्यः वैदेहः परमपदम् प्रसाद्य विष्णुम् सम्प्राप्तः सकलफलप्रदो हि विष्णुः
सर्वारंभेषु दाल्भ्यैतत् दुःस्वप्नेषु च पंडितः जपेदेकमना विष्णौ तथा मंगल्यदर्शने शमं प्रयान्ति दुष्टानि ग्रहपीडाश्च दारुणाः कर्मारंभाश्च सिद्ध्यन्ति पुण्यमाप्नोति चोत्तमम् हरिर्ददाति भद्राणि मांगल्यस्तुति संस्तुतः करोत्यखिलरूपैस्तु रक्षामक्षतशक्तिभृत्।